अङ्गम् हरेः पुलकभूषणमाश्रयन्ती भृङ्गाङ्गनेव मुकुलाभरणम् तमालम् अङ्गीकृताखिल विभूतिरपाङ्गलीला माङ्गल्यदास्तु मम मङ्गल मुग्धा वदने मुरारेः प्रेम प्रणिहितानि गतागतानि मालादृशोर्मधुकरीव महोत्पलेया सा मे श्रियं दिशतु सागरसम्भवाय आ मुदा मुकुन्दम् आनन्दकन्दमनिमेषमनङ्गतन्त्रम् के कलस्थितकनीनिकपक्ष्मनेत्रम् भूत्यै भवेन्मम भुजङ्गशयाङ्गनाया बाह्वन्तरे मधुजितश्रित कौस्तुभेया का विभाति कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कालाम्बुदालि ललितोरसिकैटभारेः धाराधरे स्फुरति आतडि मातुः मातुत्समस्त जगतां महनीय भद्राणि मे दिशतु भार्गवनन्दनाया प्राप्तं पदम् प्रथमतः खलु यत् प्रभावात् माङ्गल्यभाजि मधुमाथिनि मन्मथेन मय्यापतेत्तदिह मन्थरमीक्षणार्थम् मन्दालसञ्चमकरालय कन्यकायाः विश्वामरेन्द्रपदविभ्रमदान दक्षम् आनन्दहेतुरधिकम् मुरविद्विषोऽपि ईशन्निषीदतु मयि क्षणमीक्षणार्थम् इन्दिवरोदर सहोदरमिन्दिरायाः इष्टाविशिष्टमतयोऽपि ययादयार्द्रदृष्ट्या त्रिविष्टपपदम् सुलभं लभन्ते दृष्टिः प्रकृष्ट कमलोदर दीप्तिरिष्टाम् पुष्टिम् कृषिष्ट मम पुष्करविष्टरायाः दत्या द्रविणाम्बुधारा अस्मिन्न किञ्चन विहङ्गशिशौ विषण्णे दुष्कर्म घर्ममपनीयचिराय दूरम् नारायणप्रणयिनी नयनाम्बुवाः गीर्देवतेति गरुड्वज सुन्दरीति शाकम्भरीति शशिशेखरवल्लभेति सृष्टिस्थितिप्रलयकेलिषु संस्थितायै तस्यै नमस्त्रिभुवनैकगुरोस्तरुण्यै श्रुत्यै नमोऽस्तु शुभकर्मफलप्रसूत्यै नमोस्तु नमोऽस्तु रमणीयगुणार्णमायै शक्त्यै नमोऽस्तु शतपत्रनिकेतनाय पुष्ट्यै नमोऽस्तु पुरुषोत्तमवल्लभायै नमोऽस्तु नालीकनिभाननायै नमोऽस्तु दुग्धो दधिजन्मभूम्यै नमोस्तु, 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 नमोस्तु सोमामृतसोदरायै नमोऽस्तु नारायणवल्लभायै नमोऽस्तु हेमाम्बुजपीठिकायै नमोऽस्तु भूमण्डलनायिकायै नमोऽस्तु देवादिदयापराय नमोऽस्तु शाम्नायुधवल्लभायै नमोऽस्तु देव्यै भृगुनन्दनायै नमोऽस्तु विष्णोरुरसिस्थितायै नमोऽस्तु लक्ष्म्यै कमलालयायै नमोऽस्तु दामोदरवल्लभायै नमोऽस्तु कान्त्यै कमलेक्षणायै नमोऽस्तु भूत्यै भुवनप्रसूत्यै नमोऽस्तु देवादिभिरचितायै नमोऽस्तु नन्दात्मजवल्लभाई सम्पत्कराणि सकलेन्द्रिय साम्राज्यदानविभवानि साम्राज्यदान विभवानि सरोरुहाक्षि त्वद्वन्दनानि दुरितोद्धरणोद्यतानि मामेव मातरनिशङ्कलयन्तु मानि यत्कटाक्षसमुपासनाविधिः से स्य सकलात्तसम्पदः सन्तनोऽपि वचनाङ्गमानसै त्वां मुरारि हृदयेश्वरीं भ्रजे सदसि जनिलये सरोजहस्ते धवलतमांशुकगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरि प्रसीद मह्यम् दिग्धस्तिभिः कनककुम्भमुखावसृष्टस्वर्वाहिनी विमलचारुजलप्लुतानी प्रातर्नमामि जगतां जननीम शेषलोकाधिनाथगृहिणीममृताब्धिपुत्री कमले कमलाक्षवल्लभे त्वम् करुणापूरतनङ्गितैरपाङ्गैः अवलोकय माम किञ्चना प्रथमं पात्रमकृत्रिमं दयाया स्तुवन्ति ये स्तुतिभिरमोभिरन्वहं त्रयीमयीं त्रिभुवनमातरं रमा गुणाधिका गुरुतरभाग्यभागिनः भवन्ति ते बुधभाविताशयाः भवन्ति ते भुवि बुधभाविताशयाः भवन्ति ते भुवि बुधभाविताशया